गणपतये नमो नमः। ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಗಣಾನಾಂ ತ್ವಾ ಗಣಪತಿಗಂ ಅವಾಮಹೇ ಕವಿಂ ಕವೀನಾಮುಪಮಶ್ರವಸ್ತವಂ ಜ್ಯೇಷ್ಠರಾಜಂ ಬ್ರಹ್ಮಣಸ್ಪತ ಆನಶೃಣ್ವನ್ನೋತಿಭಿಃ ಸೀದಸಾದನಂ. ಮಹಾಗಣಾಧಿಪತಯೇ ನಮಃ. प्रणो देवी सरस्वती बाजेभिर्वाजिनीवती दीनाम इत्रियवत् आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञं वाग्देव्यै नमः. अथा गणपति अथर्वशीर्षम्. ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पक्षे माक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागं स्वस्तनोभिः व्यशेम देवैदै यदायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नष्ट्राक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु. ॐ शान्तिः शान्तिः शान्तिः. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानुमवशिष्यम् अवापश्चात्तात् अवापुरस्तात् अवोत्तरात्तात् अवादक्षिणात्तात् अवाचोद्रात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायति सर्वं जगदिदं त्वयि तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वादिवाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों. गणादीः पूर्व उच्चार्य वर्णादीस्तदनन्तरम् अनस्वारः परतरः अर्धेन तुलसिदं तारेण रुद्धम् एतत्त्वगमनस्वरूपं. ककारो पूर्वरूपम् अकारो मध्यमरूपम् अनस्वारश्च अन्त्यरूपं बिन्दुरुत्तररूपं. नादः सन्धान सगुम् इतः सन्धिः सहिषा गणेशविद्या गणकऋषिः निश्चुद्गायत्री छन्दः श्रीमहागणपतिर्देवता. ॐ गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं वृद्धं च वरदैरस्तेर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः स्वपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्. आविर्भूतं सृष्ठ्यार्धो प्रकृतेत्पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. ॐ नमो भ्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय
एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरवरदमूर्तये नमः। ॐ गं गणपतये नमः।